अथ पुरुषोत्तम कवचम ऋषय उचुः अथ नाम सहस्राख्यम वद स्तोत्रम महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्री शाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्य प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके सरिदरूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवस्वन्तं अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रता। चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्य स्यान् महात्मनाम्। हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु
कण्ठादिमध्यपर्यन्तम् श्रीगोविन्दोऽपि रक्षतु। श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः। श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक्। गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः। केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः। आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः। दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः। सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः। आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः। पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां। यमुनेति च विख्यातां देवतां च शुचिष्मतिम्। प्रपच्य पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां। तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं। ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः। प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा। दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजम्। सारूप्यं च ददौ प्राह प्रिया भव सुभक्तिता। इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे। मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस च ते द्रवे कान्ते मञ्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना। ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययौ। विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः। पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं। पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया। कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये। मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। महामारी भये चान्य भये वातासने भये। गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः। साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो। दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते। विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः। वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः। महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत्। विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां। लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां। पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत्। तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम्। यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति। हरिभक्तस्तु भवलीलां पश्यति सर्वशः। निज
दोषान् परगुणान् हरिदासे महात्मनां दैन्य प्रतिम समापनोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्य स्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदम् हृदयं गोपिकानाथो भालं मे जगदीश्वर श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कंठादि मध्य पर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिका जनकानतस्तु पायान् मध्यादिपादतः श्रीमन्मुकुन्द चरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावली प्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत् ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्य प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम् अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रता चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये
मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वर श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दिताः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावलीप्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत् ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्य प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम् अस्मिन् च ते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो
विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्यते चेत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वर श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दिताः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावलीप्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं
ब्रह्मकल्पमनिनयत् ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्य प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके सरीदरूपे दिव्यरूपे प्रविश्यताम् अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवसवन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्यते चेत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते शोथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददहवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दिताः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावली प्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः
ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्री शाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुसुवे सुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्य प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके सरिदरूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवस्वन्तं अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रता। चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्य स्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददद्वेत्र मस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कंठादिमध्यपर्यन्तं
श्रीगोविन्दोऽपि रक्षतु। श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः। श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक्। गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः। केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः। आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः। विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः। दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः। सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावली प्रियः। आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः। पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां। यमुनेति च विख्यातां देवतां च शुचिष्मतिम्। प्रपच्य पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां। तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं। ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः। प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा। दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजम्। सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता। इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे। मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस च ते द्रवे कान्ते मञ्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना। ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययौ। विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः। पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं। पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया। कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत्। महारोगैर्विमुच्यते दारुणैर्बन्धनैरपि। शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये। मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। महामारी भये चान्य भये वातासने भये। गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः। साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो। दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते। विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः। वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः। महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत्। विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां। लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां। पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत्। तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम्।
यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति। हरिभक्तस्तु भवलीलां पश्यति सर्वशः। निजदोषान् परगुणान् हरिदासे महात्मनां। दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति। ततः कृतार्थ एव स्यान् निसेव्य स्यान् महात्मनाम्। हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना। जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः। आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः। ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदम्। हृदयं गोपिकानाथो भालं मे जगदीश्वर। श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः। नेत्रे पातु ददद्वेत्र मस्त्रं वेणुधरो हरिः। मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु। कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु। श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः। श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः। श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक्। गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः। केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः। आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः। विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः। दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः। संध्यासु संधिवेलासु श्रीमच्चन्द्रावली प्रियः। आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः। पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुरा कृतयुगे देवः सविता सुषुवेषुतां। यमुनेति च विख्यातां देवतां च शुचिष्मतिम्। प्रपच्य पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां। तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतम्। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं। ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः। प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा। दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजम्। सारूप्यं च ददौ प्राह प्रिया भव सुभक्तिता। इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे। मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस च ते द्रवे कान्ते मञ्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना। ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययौ। विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः। पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं। पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया। कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये। मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। महामारी भये चान्य
भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्षः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावलीप्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवे देश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति सा कलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत् ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम् अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययौ विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः
पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धाम वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वर श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दिताः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावली प्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवे देश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति सा कलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्
ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजम् सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम् अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययौ विवसवन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रता चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्यते चेत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धाम वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान्मुच्यते शोथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवद्युषाम् यद्यदिच्छति तत् सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्यस्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दस्य शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः संध्यासु संधिवेलासु श्रीमच्चन्द्रावली प्रियः आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः।
ऋषय उचुः अथ नाम सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्री शाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवेषुतां यमुनेति च विख्यातां देवतां च शुचिष्मतिं प्रपच्य पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवे देश ततः प्राह पिता सुतां तपसा ब्राह्मणा पूर्वं जगत् सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कालिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ते रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरो तत्र वेणुनादं चकार सः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्चमयी स्रजं सारूप्यं च ददौ प्राह प्रिया भवशु भक्तिता इदं नाम्ना सहस्रं मे पठयेन विबुध्यसे मम लोके शरीररूपे दिव्यरूपे प्रविश्यताम्। अस्मिंस चौते द्रवे कान्ते मञ्जतां भुक्तिमुक्तया भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना ददत्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवस्वन्तम् अनुज्ञाप्य स्वागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद् विवस्वतः पुण्यं स्वस्तिजनं भव्य मायुषं हरिभक्तिदं पाठदादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीवनाः भाग्यवन्तः सुकृतिनः पितृभक्ता हरेः प्रिया कान्ता भवन्ति सत्कान्ता दातांश्चापि पतिव्रता। चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्यते चेत दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनी वायु महाभये मुच्यते वारिधौ मञ्जन् त्रायते चापराननपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वातासने भये गतं राज्यं गतामलक्ष्मीं रुद्धाम वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भो दारिद्र्यान् मुच्यते सोऽथ कुबेर इव जायते विद्यासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वराः वदन्यतां विधि साक्षात् लवण्यान् मदनोपमाः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद् बन्धं दिवोकषां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथां पूजयेत जगति मध्ये लोकानुग्रहकृद् भवेत् तस्य वाक् जायते वेता भूतभव्य भवज्जुषाम् यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भवलीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निसेव्य स्यान् महात्मनाम् हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासना जितेन्द्रियो वाग्यतश्च पूर्यास्यः श्वसने स्थिताः आचम्य प्राणानायम्य कृतरक्ष्यः पठेत् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु ददलवेत्र मस्त्रं वेणुधरो हरिः मूर्धादि कण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु
कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु। श्रीगोपिकाजनकानतस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः। श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक्। गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः। केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः। आपन्नं गोकुलाधीशं प्रपन्नं गिरिधारणाः विपन्नं नन्दनन्दो माम सदा व्रजपुरन्दराः। दिने कालिन्दिनी कान्तः रात्रौ श्रीराधिकेश्वरः। सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावली प्रियः। आगतो मे जगन्नाथः पृष्ठतो बदरीपतिः। पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः।